श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ह्यः अस्माभिः केचन अंशाः दृष्टाः। तेषु प्रधानः अंशः परामर्शस्य लक्षणं, क्षम्यताम् अनुमितेर्लक्षणम्। तर्कसंग्रहे मूलपङ्क्तिः इत्थं वर्तते, परामर्शजन्यं ज्ञानम् अनुमितिः। अनुमितिः का? परामर्शजन्यं ज्ञानम् अनुमितिः। अनुमितेर्लक्षणं किं? परामर्शजन्यत्वे सति ज्ञानत्वम् इति अनुमितेर्लक्षणम्। ज्ञानत्वमात्रोक्तौ प्रत्यक्षादौ अतिव्याप्तिः, परामर्शजन्यत्वं तद्वारणाय निवेशनीयम्। परामर्शजन्यत्वमात्रोक्तौ परामर्शध्वंसे अतिव्याप्तिः, तद्वारणार्थं ज्ञानत्वम् इति विशेष्योपादानम्। तथा च परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। किन्तु एवम् उच्यते चेदपि परामर्शीय अनुव्यवसायात्मके ज्ञाने अतिव्याप्तिः तदवस्था एव भवति। यतो हि परामर्शीय अनुव्यवसायः ज्ञानम् इति कृत्वा ज्ञानत्वं तत्र वर्तते, सः परामर्शजन्यः इति कृत्वा परामर्शजन्यत्वं च वर्तते। अतः परामर्शजन्यत्वे सति ज्ञानत्वम् अनुव्यवसाये आयाति, तथा च अनुमितिलक्षणस्य अतिव्याप्तिर्भवति। एतावत्पर्यन्तं ह्यः अस्माभिः चिन्तितम्। एतद्दोषवारणाय किं कर्तव्यम् इत्युक्ते एकः उपायः अस्ति। अनुव्यवसाय भिन्नत्वे सति परामर्शजन्यत्वे सति ज्ञानत्वम् इति अनुमितेर्लक्षणं क्रियते चेत् अयं दोषः अनुव्यवसाये अतिव्याप्तिर्भवति। अतिव्याप्तिरूपः दोषः वारयितुं शक्यते यद्यपि, तथापि गौरवं तु भवति। यदि दोषस्य वारणाय लघु उपायो वर्तते तर्हि स एव चेतव्यः। लघुना उपायेन दोषवारणं सम्भवति चेत् गुरुणा उपायेन तत्र दोषवारणं न कर्तव्यम्। इत्यस्यां स्थितौ कोऽपि अल्पः उपायः अस्ति वा इति चिन्तनीयम्। इत्युक्ते उपायः अस्ति। कः उपायः इत्युक्ते
परामर्शजन्यं ज्ञानम् अनुमितिः इति उक्तं खलु। अनुमितिः परामर्शजन्या भवति, अनुमितिः जन्या भवति, परामर्शः जनकः भवति। इत्युक्ते इतोपि अस्मत्परिचिता भाषा का इत्युक्ते परामर्शः कारणं भवति, अनुमितिः कार्यं भवति। परामर्शे कारणता वर्तते, अनुमितौ कार्यता वर्तते। इयं भाषापि परिचिता। परामर्शनिष्ठा कारणता, अनुमितिनिष्ठा कार्यता। साकाङ्क्षधर्मयोः परस्परं निरूप्य निरूपक भावो वर्तते इति कृत्वा प्रकृते कारणता कार्यतयोः परस्परं निरूप्य निरूपक भावो भवति। तथा च परामर्शनिष्ठ कारणता निरूपित कार्यता आश्रयः अनुमितिः। इदम् अवगन्तुं शक्यते खलु। इदं सरलम् अस्ति। चक्षुषः पुरस्तः तच्चित्रम् आगच्छेत्। परामर्शे कारणता वर्तते, अनुमितौ कार्यता वर्तते, द्वयोः निरूप्य निरूपक भावो वर्तते। सम्यक्। तर्हि परामर्शनिष्ठ कारणता निरूपिता या कार्यता, तादृशकार्यतायाः आश्रयः अनुमितिः। सम्यक् खलु। कस्य वाक्यस्य अयमर्थः? परामर्शजन्या अनुमितिः इत्यस्य अयमर्थः। परामर्शः कारणं भवति, अनुमितिः कार्यं भवति। परामर्शे कारणता वर्तते, अनुमितौ कार्यता वर्तते। परामर्शनिष्ठ कारणता, अनुमितिनिष्ठ कार्यता। परामर्शनिष्ठ कारणता निरूपित कार्यता आश्रयः अनुमितिः, अनुमितिनिष्ठ कार्यता निरूपित कारणता आश्रयः परामर्शः। इदं स्पष्टं खलु। अत्र परामर्शनिष्ठा कारणता अस्ति खलु। तस्यां कारणतायां कश्चिद् अवच्छेदकधर्मः योज्यते चेत् अस्माकं कार्यं सिद्ध्यति। इत्युक्ते अतिव्याप्तिः, अनुव्यवसाये अतिव्याप्तिः वारयितुं शक्यते। कारणतावच्छेदकधर्मः कः इति चिन्तनीयम् अस्ति। एतदर्थम् अवच्छेदकधर्मः कः इति विषये किञ्चित् ज्ञानम् अपेक्षितं। तदर्थम् अद्य प्रयासः क्रियते। सम्यक्। किं चिन्तनीयमस्ति इति पश्यन्तु। पुनः स्मारयामि। केचन अनन्तरमागताः परामर्शजन्यं ज्ञानमनुमितिः इति तर्कसङ्ग्रहे उक्तं। परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणं, प्रत्यक्षादौ अतिव्याप्तिवारणाय परामर्शजन्यत्वम् इति, परामर्शध्वंसे अतिव्याप्तिवारणाय ज्ञानत्वम् इति। तथा च लक्षणं परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणं। किन्तु एवमुच्यते चेदपि परामर्शीय अनुव्यवसाये अतिव्याप्तिर्भवति। तद्वारणाय किं कर्तव्यम् इति चर्चा चलति। तद्वारणाय परामर्शनिष्ठ कारणतावच्छेदकधर्मः कः इति सम्यक् निर्धारणं क्रियते चेत् अस्माभिः दोषवारणं कर्तुं शक्यते। सम्यक्। तर्हि कारणतावच्छेदकः धर्मः कः इति चिन्तनीयम् अस्ति। एतत् प्रसङ्गे काञ्चिदेकां कथां श्रावयित्वा अयम् अर्थः यथा स्फुटः स्यात् तथा कर्तुं शक्यते। श्रद्धया शृण्वन्तु। अहं यान् प्रश्नान् पृच्छामि, अत्यन्तं सरलान् प्रश्नान् पृच्छामि, तेषाम् उत्तरं यच्छन्तु। कश्चित् कुलालो वर्तते। कुलालस्य कर्म किम्? घटनिर्माणम्। अहं कुलालस्य निकटं गत्वा उक्तवान्, भोः पश्यन्तु, तर्कसङ्ग्रहस्थपदानि एव मया उपयुज्यन्ते, अतः तादृशः एव अर्थः स्वीकर्तव्यः। कुलालस्य निकटं गत्वा अहं पृष्टवान्, अहम् उक्तवान्। किम् उक्तं मया? अहम् एकं पदार्थम् आनीतवान् अस्मि,
घटनिर्माणार्थं स्वीकरोतु। सम्यक् श्रूयताम्। अहम् एकं पदार्थम् आनीतवान् अस्मि, घटनिर्माणार्थं स्वीकरोतु। कुलालः किं वदिष्यति? कोऽपि पदार्थः घटनिर्माणार्थं स्वीकर्तुं शक्यते वा? तर्हि कुलालः प्रथमतः पृच्छति, कः पदार्थः भवता आनीतः? तत् उच्यताम्, अनन्तरं स्वीकर्तव्यं न वा इति अहं चिन्तयामि। सम्यक् खलु? कः पदार्थः भवता आनीतः वर्तते? पदार्थः आनीतः स्वीकरोतु इत्युक्ते स्वीकर्तुं शक्यते वा? घटनिर्माणार्थं तस्य उपयोगः अस्ति न वा इत्यपि ज्ञातव्यं खलु? तर्हि कुलालः पृच्छति, कः पदार्थः भवता आनीतः? अहम् उत्तरमुक्तवान्, भोः तत् एकं द्रव्यं, मया द्रव्यम् आनीतमस्ति। अतः मया उक्तं तर्कसङ्ग्रहस्थपदानि। पदार्थ इत्युक्ते वस्तु इति न। पदार्थाः सन्ति खलु, सः पदार्थः विवक्षितः। कः पदार्थः भवता आनीतः? अहमुक्तवान्, मया एकं द्रव्यम् आनीतमस्ति भोः, कृपया घटनिर्माणार्थं स्वीकरोतु। स्वीकरिष्यति वा? द्रव्यम् आनीतं मया, स्वीकरोति वा? न स्वीकरोति खलु? किं पृच्छति? किं तद्द्रव्यम् इति पृच्छति। अहमुक्तवान्, मया पृथिवीद्रव्यम् आनीतमस्ति भोः, स्वीकरोतु। स्वीकरोति वा? इदानीं पृथिवीद्रव्यम् इत्युक्ते इदमपि पृथिवीद्रव्यम्, इदमपि पृथिवीद्रव्यम्, इदमपि पृथिवीद्रव्यं खलु। तर्कसङ्ग्रहपरिभाषां मनसि निधाय पश्यतु। पृथिवीम् आनीतवान् इत्युक्ते पृथिवीं न आनीतवान्, पृथिवीत्वजातिमत् किञ्चित् मया आनीतमस्ति इति। सम्यक् खलु? यत्र पृथिवीत्वं वर्तते तादृशं द्रव्यं मया आनीतमस्ति, भवान् स्वीकरोतु इत्युक्ते कुलालः किं वदेत्? पृथिवी आनीता इति पर्याप्तं न, किं, का पृथिवी, कः नाम कः पदार्थः इति न, कीदृशी पृथिवी आनीता वर्तते इति वक्तव्यं न वा? अहमुक्तवान्, तत् दीर्घम् अस्ति भोः, दीर्घं किञ्चित् मया आनीतं वर्तते, स्वीकरोति वा? इत्युक्ते किं वदेत्? दीर्घम् इति कृत्वा घटनिर्माणार्थं स्वीकर्तुं शक्यते वा? कस्मिंश्चित् पृथिवीद्रव्ये दीर्घत्वं वर्तते, तावता घटनिर्माणं कर्तुं शक्यते वा? अहमुक्तवान्, तत् पीतवर्णीयं भोः, पीतं रूपं तत्र वर्तते, येल्लो कलर्, तत् स्वीकरोतु इत्युक्ते अङ्गीकरिष्यति वा? सः किं पृच्छति? वो दण्डः चेत् दीयतां, घटनिर्माणार्थं स्वीकरोमि इति वदिष्यति। दीर्घं वा, पीतं वा, पृथिवी वा, द्रव्यं वा, पदार्थो वा इति स्वीकरोति वा? वो दण्डश्चेत् दीयताम्, अहं घटनिर्माणार्थं स्वीकरोमि। किं दण्डः पदार्थो न वा? दण्डः पदार्थः एव खलु, दण्डः द्रव्यं न वा? द्रव्यमेव खलु। तर्हि यदा मया उक्तं द्रव्यम् आनीतमस्ति स्वीकरोतु, तेन किमर्थं न स्वीकृतं? द्रव्यमेव खलु मया आनीतम्। अस्तु, दण्डः पृथिवीद्रव्यं न वा? दण्डे पृथिवीत्वं वर्तते खलु। तर्हि पृथिवी मया आनीता वर्तते, यत्र पृथिवीत्वं वर्तते तादृशं द्रव्यं मया आनीतम् इति यदा मया उक्तं, तदानीं किमर्थं कुलालः न स्वीकृतवान्? किं दण्डे पृथिवीत्वं नास्ति वा? पृथिवीत्वं वर्तते, किन्तु कुलालः न स्वीकरोति। अस्तु, दण्डे दीर्घत्वं वर्तते वा? मया उक्तं दीर्घं द्रव्यम् आनीतमस्ति, स्वीकरोतु इति, सः स्वीकरोति वा? सः किं वदति? दण्डश्चेत् दीयताम्, अन्यथा मास्तु। एवं कथयितुः कुलालस्य कः अभिप्रायः? दण्डश्चेत् दीयतां, घटनिर्माणार्थं स्वीकरोमि, एवं वदति खलु। तस्य अभिप्रायः कः? यः पदार्थः, यत् द्रव्यं भवता आनीतं, यत् पृथिवीद्रव्यं भवता आनीतं, यत् दीर्घं द्रव्यं भवता आनीतं, यत् पीतवर्णीयं द्रव्यं भवता आनीतं, तत्सर्वं तिष्ठतु, तत्र दण्डत्वम् अस्ति न वा इति तस्य प्रश्नस्य आशयः।
दण्डः घटस्य कारणं, किन्तु दण्डः घटस्य कारणं कुतः? दण्डः एकः पदार्थः इति कृत्वा घटस्य कारणं वा? दण्डे पदार्थत्वं वर्तते, अतः दण्डः घटस्य कारणम्। इदं सम्यक् भवति वा? किं पदार्थत्वं दण्डे नास्ति वा? पदार्थत्वं दण्डे अस्ति, किन्तु दण्डः पदार्थः इति कृत्वा घटस्य कारणं वा? न। दण्डे द्रव्यत्वमस्ति वा? द्रव्यत्वमस्ति खलु? तर्हि दण्डे द्रव्यत्वमस्ति इति कृत्वा दण्डः घटस्य कारणम्। इदं सम्यक् भवति वा? न भवति खलु? दण्डे पृथिवीत्वं वर्तते, अतः घटस्य कारणम्। इदं सम्यक् भवति वा? सम्यक् न भवति खलु? मम विवक्षा अवगम्यते? दण्डे पदार्थत्वं तिष्ठतु, द्रव्यत्वं भवतु, पृथिवीत्वं भवतु, दीर्घत्वं भवतु, पीतं रूपं भवतु, किन्तु इदं सर्वं दण्डे अस्ति इति कृत्वा दण्डः घटस्य कारणम् इति उच्यते वा? एतत् सर्वं दण्डे नास्ति इति मया न उच्यते। दण्डे एतत् सर्वम् अस्ति, किन्तु दण्डः घटस्य कारणं कुतः? तत्र दण्डत्वम् अस्ति इति कृत्वा। तादृशः एकः पदार्थः चिन्तनीयः। रज्जुं स्वीकुर्वन्तु, तत्र पदार्थत्वमस्ति, पृथिवीत्वमस्ति, द्रव्यत्वमस्ति, पीतरूपमपि स्यात्, कदाचित् दीर्घत्वमपि अस्ति। तर्हि रज्जुना घटः निर्मातुं शक्यते वा? एते सर्वे धर्माः रज्ज्वामपि सन्ति, घटेपि सन्ति, दण्डेपि सन्ति। तर्हि दण्डः एव उपयुज्यते, रज्जुस्तु न उपयुज्यते। कुतः? दण्डत्वम् अस्ति चेत् दण्डः घटस्य कारणं भवति। किञ्चित् पृथिवीद्रव्यं, किञ्चित् दीर्घं पीतवर्णीयं पृथिवीद्रव्यं कदा घटस्य कारणं भवति? यदा तत्र दण्डत्वमस्ति। दण्डत्वं नास्ति चेत् एते सर्वे धर्माः तिष्ठन्तु तस्मिन् पदार्थे, तावता घटस्य निर्माणार्थम् उपयोगः कर्तुं न शक्यते। सम्यक् वा? सम्यक्। तर्हि यस्मिन् धर्मे विद्यमाने सति सः दण्डः घटस्य कारणं भवति, यस्मिंश्च धर्मे अविद्यमाने सति स एव दण्डः घटस्य कारणं न भवति, सः धर्मः दण्डनिष्ठकारणतायाः अवच्छेदकः। इदं वाक्यं सम्यक् स्मरन्ति चेत् अवच्छेदकपदार्थः अत्यन्तं स्पष्टो भवति। पश्यन्तु, पुनरेकवारं वदामि। दण्डः घटस्य कारणं स्पष्टं। दण्डे कारणता वर्तते, घटे कार्यता वर्तते। दण्डनिष्ठा कारणता, घटनिष्ठा कार्यता, दण्डनिष्ठकारणता निरूपितकार्यताश्रयः घटः, घटनिष्ठकार्यतानिरूपितकारणताश्रयः दण्डः। इदं स्पष्टं खलु? अथवा अत्र लेखनीयं वा? स्पष्टमेव। दण्डनिष्ठकारणतानिरूपितकार्यताश्रयः घटः, घटनिष्ठकार्यतानिरूपितकारणताश्रयः दण्डः। स्पष्टं खलु? इदं दण्डे कारणता वर्तते खलु? कारणतावच्छेदकः धर्मः कः इति चिन्तनीयमस्ति। किमर्थं? तस्य प्रश्नस्य सरलया भाषया कः अर्थः इत्युक्ते, किमर्थं दण्डः घटस्य कारणं? दण्डे तादृशः कः धर्मः अस्ति, यः धर्मः अस्ति इति कृत्वा दण्डः घटस्य कारणम्। यदि सः धर्मः न स्यात् तर्हि दण्डः घटस्य कारणमेव न स्यात्। सम्यक्। यस्मिन् धर्मे विद्यमाने सति दण्डः घटस्य कारणं भवति, यस्मिंश्च धर्मे अविद्यमाने सति स एव घटस्य कारणं न भवति, सः धर्मः दण्डनिष्ठकारणतायाः अवच्छेदकः। दण्डे बहवः धर्माः सन्ति। पदार्थत्वं वर्तते, द्रव्यत्वं वर्तते, पृथिवीत्वं वर्तते, पीतं रूपं वर्तते, दीर्घत्वम् इति परिमाणं वर्तते। किन्तु एतत् सर्वं वर्तते इति कृत्वा दण्डः घटस्य कारणम् इति उच्यते वा? नोच्यते खलु? तर्हि तादृशः कः धर्मः दण्डे अस्ति, यः अस्ति इति कृत्वा दण्डः घटस्य कारणं भवति? दण्डत्वम्। सम्यक् अवगम्यते?
तर्हि दण्डत्वमेव प्रकृतस्थले दण्डनिष्ठकारणतायाः अवच्छेदकम्। कस्मिंश्चित् पदार्थे दण्डत्वं नास्ति चेत् तेन पदार्थेन चक्रभ्रमणादिकं कृत्वा घटनिर्माणं नैव शक्यते। सम्यक्। यद्यपि दण्डे बहवः धर्माः स्युः किन्तु घटनिष्ठकार्यतानिरूपितकारणतायाः अवच्छेदकः धर्मः कः इति प्रश्नस्य कः आशयः? दण्डे तादृशः कः धर्मः अस्ति यः धर्मः दण्डे अस्ति इति कृत्वा दण्डः घटस्य कारणम्। अवगतं वा? दण्डे बहवः धर्माः स्युः किन्तु तादृशः कः धर्मः यः धर्मः दण्डे अस्ति इति कृत्वैव दण्डः घटस्य कारणं भवति। मम विवक्षा अवगम्यते? अर्थः स्पष्टः अस्ति? अन्यदेकम् उदाहरणं पश्यामः। दण्डः दण्डरूपस्य कारणं न वा इति उच्यताम्। दण्डः दण्डरूपस्य कारणं न वा? कारणं खलु? दण्डः दण्डरूपस्य समवायि कारणम्। सम्यक्। दण्डः दण्डरूपस्य समवायि कारणम्। कुतः? दण्डरूपं दण्डे समवायसम्बन्धेन तिष्ठति इति कृत्वा। सम्यक्। तर्हि इदानीं पश्यन्तु, यथा पूर्वम् अस्माभिः उक्तं दण्डजन्यो घटः, तद्वत् इदानीं वक्तुं शक्यते दण्डजन्यं दण्डरूपं। दण्डः कारणं, दण्डरूपं कार्यं। सम्यक् अस्ति? दण्डः कारणं, दण्डरूपं कार्यं, दण्डे कारणता। सम्यक्। दण्डरूपे कार्यता, दण्डनिष्ठकारणता, दण्डरूपनिष्ठकार्यता, साकाङ्क्षधर्मयोः परस्परं निरूप्य निरूपकभावः, तथा च दण्डनिष्ठकारणतानिरूपितकार्यताश्रयः दण्डरूपं, दण्डरूपनिष्ठकार्यतानिरूपितकारणताश्रयः दण्डः। सम्यक्। अत्रापि समानं प्रश्नं करोमि। दण्डे तादृशः कः धर्मः अस्ति यः धर्मः अस्ति इति कृत्वा दण्डः दण्डरूपस्य कारणं भवति? दण्डे बहवः धर्माः सन्ति खलु? पदार्थत्वं, पदार्थत्वम् अस्ति इति कृत्वा दण्डः स्वरूपस्य, स्वरूपस्य न स्वरूपस्य, स्वनिष्ठरूपस्य कारणं भवति वा? नास्ति खलु? तथा अस्ति वा? चिन्तयन्तु सम्यक्। चिन्तनार्थं महान् अवकाशः अस्ति। दण्डे दीर्घत्वं वर्तते, अतः दण्डः दण्डरूपस्य कारणम्। इदं सम्यक् भवति वा? न भवति खलु? दण्डे पृथिवीत्वं वर्तते, अतः दण्डः दण्डरूपस्य कारणम्। सम्यक् वा? तर्हि कः धर्मः दण्डे अस्ति यः धर्मः दण्डे अस्ति इति कृत्वा? अस्तु, रूपं प्रति किं कारणं तदुच्यतां? दण्डरूपं तिष्ठतु। स्वाश्रयः द्रव्यं। सम्यक्। रूपं प्रति किं कारणं? तर्हि दण्डे द्रव्यत्वमस्ति इति कृत्वा पश्यन्तु, रूपं प्रति स्वाश्रयः द्रव्यं कारणं न वा? नियमः कीदृशः? रूपं प्रति स्वाश्रयः द्रव्यं समवायि कारणम् इति खलु? तर्हि दण्डः दण्डरूपस्य कारणं कुतः? दण्डे द्रव्यत्वमस्ति इति कृत्वा। सम्यक् अवगम्यते? यतः दण्डे द्रव्यत्वम् अस्ति अतः दण्डः दण्डरूपस्य कारणम्। दण्डे दीर्घत्वम् अस्तु, पृथिवीत्वम् अस्तु, पदार्थत्वम् अस्तु, तावता दण्डः दण्डरूपस्य कारणं न। यतः दण्डे द्रव्यत्वम् अस्ति अतः दण्डः स्वनिष्ठरूपस्य समवायि कारणं भवति। इदम् अवगम्यते? इदमवगम्यते खलु? अन्ये के पदार्थाः दण्डजन्याः सन्ति? किञ्चित् वक्तुं शक्यते वा?
दण्डजन्याः के पदार्थाः पदार्थद्वयम् अस्माभिः चिन्तितम् एतावता दण्डजन्यो घटः दण्डजन्यं दण्डरूपम् अन्यः कः पदार्थः दण्डात् जायते किम् तत्तु नाम समानं खलु इत्युक्ते घटनिर्माणार्थं ओके भ्रमिक्रिया समवायसम्बन्धेन दण्डे वर्तते इति वा भ्रमिक्रिया चक्रे खलु समवायसम्बन्धेन वर्तते तस्य समवायिकारणं चक्रं दण्डस्तु तत्रापि घटवद् निमित्तकारणमेव नाम मम आशयः कः भ्रमिक्रिया दण्डजन्या किन्तु घटनिर्माणप्रक्रियास्था एव भ्रमिक्रिया उच्यते खलु तज्जातं दण्डः घटस्य जनकः इति उक्त्वा तत्सर्वम् आगतं तत्र पृथक् स्थलं वदन्तु अन्यत् स्थलं तज्जातम् इदानीं दण्डे गन्धो वर्तते दण्डे रूपं वर्तते दण्डे अन्यः कोऽपि गुणः वर्तते तत्सर्वस्य दण्डः कारणं कुतः इत्युक्ते स्वाश्रयः द्रव्यं समवायिकारणं द्रव्यत्वेन रूपेण दण्डः तत्र कारणम् अन्यत् वदन्तु ह्यः नाम अत्यन्तम् अपरिचितं नास्ति इदं ह्यः भवन्तः परामर्शजन्यान् पदार्थान् उक्तवन्तः खलु तद्वत् चिन्तयन्तु परामर्शध्वंसः परामर्शजन्यः खलु तर्हि दण्डध्वंसः दण्डजन्यः इति स्वीकर्तुं शक्यते दण्डजन्यः दण्डध्वंसो न वा दण्डध्वंसं प्रति दण्डः कारणं न वा अस्ति खलु समानः प्रश्नः किमर्थं दण्डे तादृशः कः धर्मः अस्ति यः धर्मः अस्ति इति कृत्वा दण्डः दण्डध्वंसस्य कारणं दण्डः कारणं दण्डे कारणता दण्डध्वंसः कार्यं दण्डध्वंसे कार्यता दण्डनिष्ठा कारणता दण्डध्वंसनिष्ठा कार्यता दण्डनिष्ठकारणता निरूपितकार्यताश्रयः दण्डध्वंसः दण्डध्वंसनिष्ठकार्यता निरूपितकारणताश्रयः दण्डः सम्यक् कारणतावच्छेदकः धर्मः कः इति प्रश्नः प्रश्नस्य आशयः कः कुतः दण्डः दण्डध्वंसस्य कारणं दण्डे तादृशः कः धर्मः अस्ति यः धर्मः दण्डे अस्तीति कृत्वा दण्डः दण्डध्वंसस्य कारणं सः धर्मः कारणतावच्छेदको भवति दण्डे बहवः धर्माः सन्ति खलु दण्डे तादृशं किमस्ति यदस्ति इति कृत्वा तर्हि ध्वंसं प्रति किं कारणमिति चिन्तनीयं पश्यन्तु रूपं प्रति किं कारणं रूपं प्रति स्वाश्रयः द्रव्यं कारणम् इति अस्ति खलु नियमः अतः द्रव्यत्वं तत्र कारणतावच्छेदकं तद्वत् ध्वंसं प्रति किं कारणम् इति नियमं जानन्ति चेत् प्रतियोगी कारणं ध्वंसं प्रति प्रतियोगी कारणं भवति सम्यक् अवगम्यते वा तर्हि दण्डध्वंसं प्रति दण्डः कुतः कारणं दण्डे प्रतियोगित्वम् इति कश्चित् धर्मो वर्तते इति कृत्वा कारणम् अवगतं वा दण्डे द्रव्यत्वं पदार्थत्वं दीर्घत्वं पीतरूपं पृथिवीत्वं किं वा भवतु तत्सर्वमस्ति इति कृत्वा ध्वंसं प्रति दण्डः कारणं वा न यतः दण्डे प्रतियोगित्वं वर्तते अतः दण्डः दण्डध्वंसस्य कारणं सम्यक् सम्यक् खलु अवगम्यते इतोपि कोऽपि पदार्थः ज्ञायते वा यः दण्डजन्यः वर्तते पृथक् स्थलं वदन्तु गुणानां क्रियाणां स्थलं समाप्तम् अन्यत् किमपि स्थलम् पश्यन्तु एतावत्पर्यन्तं पदार्थत्रयं चिन्तितं दण्डजन्यः घटः दण्डजन्यं दण्डरूपं दण्डजन्यः दण्डध्वंसः इतोपि एतादृशः कार्यकारणभावः उपलभ्यते वा किं दण्डात् संस्कारो जायते वा दण्डात् संस्कारो जायते वा संस्कारः तु अनुभवात् वा ज्ञानात् वा जायते दण्डः इति पृथिवी द्रव्यम्
अस्तु, किन्तु भवता एकं हिण्ट् दत्तं। दण्डविषयकप्रत्यक्षज्ञानं प्रति दण्डः कारणम्। घटविषयकप्रत्यक्षज्ञानं भवेत् चेत् घटो भवेत् खलु प्रथमतः। अवगतं वा? दण्डज्ञानं प्रति दण्डः कारणमिति वक्तुं न शक्यते। दण्डविषयकं परोक्षज्ञानम् अथवा अतीतदण्डविषयकज्ञानम् अनागतदण्डविषयकज्ञानं चेत् तत्र दण्डः कारणं न, नियतपूर्ववृत्तित्वं नास्ति। किन्तु दण्डविषयकं प्रत्यक्षज्ञानं जायते चेत् अवश्यं तत्र दण्डः कारणम्। सम्यक् खलु? सम्यक्। तर्हि यद्यपि मम मनसि वर्तते दण्डविषयकं प्रत्यक्षज्ञानं, किन्तु वाक्यं दीर्घं भवति इति कृत्वा दण्डज्ञानम् इति अहं वदामि। तस्य अर्थं मनसि स्थापयन्तु। प्रत्यक्षज्ञानमेव मम विवक्षितम् अस्ति। दण्डज्ञानं प्रति दण्डः कारणम्। सम्यक् न वा? घटं प्रति दण्डः कारणं, दण्डरूपं प्रति दण्डः कारणं, दण्डध्वंसं प्रति दण्डः कारणं, तद्वत् दण्डज्ञानं प्रत्यपि दण्डः कारणम्। दण्डजन्यं दण्डज्ञानं। दण्डजन्यो घटः, दण्डजन्यं दण्डरूपं, दण्डजन्यः दण्डध्वंसः। एवमेव चतुर्थं स्थलं वर्तते दण्डजन्यं दण्डज्ञानम्। सम्यक्। दण्डः दण्डविषयकप्रत्यक्षज्ञानं प्रति कारणम्। कुतः? दण्डे कुतः इत्युक्ते दण्डे तादृशः कः धर्मः अस्ति? विषयत्वं। प्रत्यक्षज्ञानं प्रति विषयस्य कारणत्वं वर्तते। सम्यक्। प्रत्यक्षज्ञानं प्रति विषयः कारणम्। सम्यक् वा? यतः दण्डे विषयत्वं वर्तते अतः दण्डः स्वविषयकप्रत्यक्षज्ञानस्य कारणं भवति। सम्यक्। सम्यक् वा? स्थलचतुष्टयम् अवगतम्? दण्डत्वेन रूपेण अहं बहुभिः प्रकारैः तमेव अंशं ज्ञापयितुम् इच्छामि। मया यादृशवाक्यानि उच्यन्ते तानि वाक्यानि स्मरन्तु। नाम विविधैः प्रकारैः स एव अर्थः उच्यते। दण्डत्वेन रूपेण दण्डः घटस्य कारणम्। सम्यक्। इतः परम् अर्थः अवगतः अस्ति। वाक्यप्रयोगः कथं कर्तव्यः इत्येव। दण्डत्वेन रूपेण दण्डः घटस्य कारणम्। सम्यक्। द्रव्यत्वेन रूपेण दण्डः दण्डरूपस्य कारणम्। सम्यक् अवगन्तुं शक्यते? स्पष्टं खलु? प्रतियोगित्वेन रूपेण दण्डः दण्डध्वंसस्य कारणम्। इदं सम्यक् अस्ति? विषयत्वेन रूपेण दण्डः दण्डज्ञानं प्रति कारणम्। सम्यक्। प्रकारान्तरेण यतः दण्डे दण्डत्वमस्ति अतः दण्डजन्यः घटः। सम्यक्। यतः दण्डे द्रव्यत्वमस्ति अतः दण्डः दण्डरूपस्य कारणम्। यतः दण्डे प्रतियोगित्वमस्ति अतः दण्डः दण्डध्वंसस्य कारणम्। यतः दण्डे विषयत्वम् अस्ति अतः दण्डः दण्डज्ञानस्य कारणम्। सम्यक्। प्रकारान्तरेण दण्डत्वेन दण्डजन्यो घटः, द्रव्यत्वेन दण्डजन्यं दण्डरूपं, प्रतियोगित्वेन दण्डजन्यः दण्डध्वंसः, विषयत्वेन दण्डजन्यं दण्डज्ञानम्। सम्यक् वा? तृतीयायाः अवच्छेदकत्वम् अर्थः इति नैयायिकाः वदन्ति एतादृशस्थले। दण्डत्वेन दण्डजन्यो घटः अस्य कोऽर्थः? अर्थः ज्ञातः, कथं वक्तव्यम् इति चिन्तयन्तु। अर्थः ज्ञातः खलु? अर्थः एतावानेव। दण्डः दण्डः घटस्य कारणमिति उच्यते। कुतः? दण्डे तादृशं किमस्ति? दण्डे तादृशः कः धर्मः अस्ति? यस्मिन् इदं वाक्यं लिखन्तु।
यस्मिन् धर्मे विद्यमाने सति सदण्डः घटस्य कारणं भवति। यस्मिंश्च धर्मे, पुनः वदामि, यस्मिन् धर्मे विद्यमाने सति सदण्डः घटस्य कारणं भवति। यस्मिंश्च धर्मे अविद्यमाने सति स एव दण्डः घटस्य कारणं न भवति। यस्मिंश्च धर्मे अविद्यमाने सति स एव दण्डः घटस्य कारणं न भवति। सः धर्मः दण्डनिष्ठकारणतायाः अवच्छेदकः। सः धर्मः दण्डनिष्ठकारणतावच्छेदकः। सम्यक् एवमेव रूपेण चतुर्णामपि स्थलानाम् अनन्तरं वर्णनं कुर्वन्तु। सः धर्मः कः? दण्डत्वं प्रकृते। यतः इदं वाक्यं लिखितं खलु, यतः दण्डे दण्डत्वम् अस्ति अतः दण्डः घटस्य कारणम्। इदं लिखितं खलु, यतः दण्डे द्रव्यत्वम् अस्ति अतः दण्डः दण्डरूपस्य कारणम्। स्पष्टम्? इतः परम् अत्र किं वक्ति? अत्र इत्युक्ते अत्र नास्ति। दण्डनिष्ठकारणतानिरूपितकार्यताश्रयः घटः, तत्र कारणतावच्छेदकं दण्डत्वं। यतो हि दण्डत्वमस्ति इति कृत्वैव दण्डः घटस्य कारणम्। सम्यक् कथं वक्तव्यम्? यदि दण्डनिष्ठकारणता वर्तते खलु, दण्डे कारणता वर्तते, दण्डनिष्ठकारणता वर्तते, कारणतावच्छेदकः धर्मः कः इति खलु चिन्तितं? किं? दण्डत्वं। सम्यक् दण्डत्वम् अवच्छेदकम्। अवच्छिन्ना का? कारणता। दण्डत्वम् अवच्छेदकम्, अवच्छेदं करोति। दण्डत्वम् अवच्छेदं करोति। कस्य अवच्छेदकं करोति? कस्याः अवच्छेदकं करोति? अवच्छेदं करोति? कारणतायाः अवच्छेदं करोति। तर्हि कारणता दण्डत्वेन अवच्छिन्ना भवति। दण्डत्वं कारणतायाः अवच्छेदकम्। दण्डत्वं कारणतायाः अवच्छेदकम्। सम्यक् दण्डत्वेन अवच्छिन्ना कारणता। दण्डत्वेन अवच्छिन्ना कारणता। समासः क्रियते चेत् दण्डत्वावच्छिन्ना कारणता। तृतीया तत्पुरुषः। दण्डत्वेन अवच्छिन्ना, दण्डत्वावच्छिन्ना। दण्डत्वावच्छिन्ना कारणता। कर्मधारय समासः। दण्डत्वावच्छिन्न कारणता। सुन्दरः रामः सुन्दररामः इतिवत् दण्डत्वावच्छिन्ना कारणता, दण्डत्वावच्छिन्न कारणता। सम्यक् सम्यक् अस्ति खलु? तर्हि पश्यन्तु, एतावत्पर्यन्तम् अस्माभिः किमुक्तम्? एतावत्पर्यन्तं किमुक्तं? दण्डनिष्ठकारणतानिरूपितकार्यताश्रयः घटः इति उक्तं खलु? तत्र कारणतावच्छेदकधर्मः कः इति अस्माकं जिज्ञासा आसीत्। इतः परं सा जिज्ञासा नास्ति, यतो हि कारणतावच्छेदको धर्मः लब्धः। कः धर्मः? दण्डत्वं। तर्हि वयं जानीमः, किं जानीमः? दण्डनिष्ठकारणतायाः अवच्छेदकं दण्डत्वम् इति जानीमः खलु? दण्डनिष्ठकारणता दण्डत्वावच्छिन्ना वर्तते इति जानीमः खलु? तर्हि इतः परं किं वक्तव्यं? दण्डनिष्ठा दण्डत्वावच्छिन्नकारणता। सम्यक् दण्डनिष्ठा दण्डत्वावच्छिन्नकारणता, तादृशकारणतानिरूपितकार्यताश्रयः घटः। सम्यक् एकं स्टेप् इतोपि अग्रे। दण्डनिष्ठ इति मास्तु, इतः परं दण्डनिष्ठ इति मास्तु। किं वक्तव्यं? दण्डत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयः घटः। सम्यक् इदं कस्य वाक्यस्य अर्थः? अयं कस्य वाक्यस्य अर्थः? दण्डत्वेन दण्डजन्यः घटः
इत्युक्ते दण्डत्वावच्छिन्न जनकता निरूपित जन्यतावान् घटः इति। जनकता कारणता समाना, जनकं कारणम् इति समानं। सम्यक् दण्डत्वेन दण्डजन्यो घटः, अस्य कोऽर्थः? दण्डत्वावच्छिन्न कारणता निरूपित कार्यताश्रयः घटः। सम्यक् अवगम्यते? द्रव्यत्वेन दण्डजन्यं दण्डरूपम्। पूर्वं किम् उच्यते स्म? दण्डनिष्ठ कारणता निरूपित कार्यताश्रयः दण्डरूपम्। कारणतावच्छेदकं किम्? दण्डे तादृशः कः धर्मः अस्ति? यः धर्मः अस्ति इति कृत्वा दण्डः दण्डरूपस्य कारणं, सः धर्मः द्रव्यत्वम्। यतः दण्डे द्रव्यत्वम् अस्ति, अतः खलु दण्डः दण्डरूपस्य समवायिकारणं, रूपं प्रति स्वाश्रयः द्रव्यं कारणं। तर्हि प्रकृतस्थले कारणतावच्छेदकं किं? द्रव्यत्वम्। सम्यक् द्रव्यत्वेन अवच्छिन्ना कारणता, द्रव्यत्वावच्छिन्न कारणता। सम्यक् तर्हि द्रव्यत्वेन दण्डजन्यं दण्डरूपं कोऽर्थः? द्रव्यत्वावच्छिन्न कारणता निरूपित कार्यताश्रयः दण्डरूपम्। सम्यक् अस्ति? अर्थः अवगन्तुं शक्यते? क्लेशः नास्ति कोऽपि? नास्ति खलु? स्पष्टम्? अनन्तरं तृतीयं स्थलं किमासीत्? प्रतियोगित्वेन रूपेण दण्डजन्यः दण्डध्वंसः। यतः दण्डे प्रतियोगित्वं वर्तते, अतः दण्डध्वंसं प्रति दण्डः कारणम्। सम्यक् प्रतियोगित्वेन दण्डजन्यः दण्डध्वंसः इत्युक्ते प्रतियोगित्वावच्छिन्न कारणता निरूपित कार्यताश्रयः दण्डध्वंसः। सम्यक् अस्ति? चतुर्थं स्थलं किम्? विषयत्वेन। तदेव विषयत्वे, प्रथमं वाक्यं किं? विषयत्वेन दण्डजन्यं दण्डज्ञानं, विषयत्वावच्छिन्न कारणता निरूपित कार्यताश्रयः दण्डज्ञानम्। सम्यक् वा? अयं विचारः स्पष्टः अस्ति वा? कोऽपि क्लेशो नास्ति? अवच्छेदकम्, अवच्छेदको धर्मः इत्यस्य अर्थः अवगतः? यतो हि बहुवारम् एतादृशाः प्रयोगाः तत्र तत्र ग्रन्थे सन्ति। अद्वैतसिद्धिः यैः पठिता तैः इदम् अवगम्येत। ज्ञाननिवर्तित्वं, ज्ञानत्वेन ज्ञाननिवर्तित्वं, ज्ञानत्वव्याप्यधर्मेण ज्ञाननिवर्तित्वम् इति अस्ति खलु? सर्वं किं? तृतीया किमर्थम्? अवच्छेदकं धर्मं सूचयितुम्। अन्यत्र कुत्रापि एतादृशः प्रयोगः पूर्वं दृष्टो वा? न दृष्टो वा? न्यायबोधिन्यां तु तदेव खलु निरूपणीयम्। अन्यत्र तर्कशास्त्रे तु अस्ति एव। अस्तु, अयम् अंशः अवगतः वा? अयम् अंशः अवगतः? अवश्यं भूषणसारे भवति, शेखरे भवति। व्युत्पत्तिवादे अवश्यं भवति। सम्यक् खलु? स्पष्टं? यद्यत् नोट् कर्तव्यमासीत् तत् नोट् कृतं वा? ह्यः मया बहु कार्यमुक्तमासीत्, तत् केनापि कृतमस्ति वा? श्लोकान्वेषणं, विश्वगुणादर्शचम्पूकाव्यं दृष्टं वा? श्लोकाः अन्विष्टाः वा? गूगल् उपयोगः कृतो वा? दृष्टं वा? सर्वे श्लोकाः लब्धाः? तत्तु मयैव उक्तं खलु। न तेषां समस्या का इत्युक्ते भवन्तः मैक् मध्ये न वदन्ति चेत् रेकार्डिङ्ग् मध्ये न आगच्छति। तेन क्लेशः कः इत्युक्ते मध्ये किञ्चित् गेप्। यः कालान्तरे रेकार्ड् पश्यति, अयं मध्ये किमपि उक्तवान्, अनन्तरं निमेषद्वयम् एवमेव कुत्रचित् पश्यति, अनन्तरं किमपि अबद्धमेव वदति, यतोहि सङ्गतं नास्ति। वस्तुतः वक्ता
प्रश्नस्य उत्तरं वदति किन्तु प्रश्नः रेकार्ड् मध्ये नास्ति तर्हि असङ्गतं किमपि उक्तं 5 मिनिट्स् अनन्तरम् इति भविष्यति। अतः ते वदन्ति प्रश्नः अस्ति चेत् मैक् मध्ये वदन्तु इति। अन्यदपि कार्यं सूचितमासीत् खलु, श्लोकसङ्ग्रहः इति एकम्, अन्यन्नासीद् वा किमपि? व्याकरणे नियमः कश्चिदस्ति इति उक्तं खलु। कः नियमः? केवलं कार्यं किमासीत् इत्येव स्मर्यते, कार्यं कृत्वा नागम्यते। ह्यः विरामः आसीत् खलु, अतः ग्रन्थालयः उद्घाटितो नासीद् वा? अद्य उद्घाटितो भविष्यति वा? तर्हि इदं सर्वम् अद्य कर्तुं शक्यते वा? शक्यते खलु? तर्हि अद्य दृष्ट्वा आगच्छन्तु। निद्रा? प्रकृतमनुसरामः। परामर्शजन्याः 4 पदार्थाः लब्धाः खलु, तत्र कारणतावच्छेदकं किम् इति लभ्यते चेत् लघुना उपायेन कार्यं सिद्ध्यति। अनुव्यवसाये अतिव्याप्तिः वारयितुं शक्यते। सम्यक्। परामर्शजन्या अनुमितिः, परामर्शजन्यः परामर्शध्वंसः, परामर्शजन्यः परामर्शसंस्कारः, परामर्शजन्यः परामर्श अनुव्यवसायः। सम्यक् सम्यक् खलु? द्वितीयं स्थलं स्पष्टं। परामर्शजन्यः परामर्शध्वंसः, इदं स्पष्टं खलु? कुतः? कारणतावच्छेदको धर्मः कः? प्रतियोगित्वं। ध्वंसं प्रति प्रतियोगिनः कारणत्वं वर्तते इति नियमम् अनुसृत्य खलु दण्डः दण्डध्वंसस्य कारणम् इति उच्यते। यतः दण्डे प्रतियोगित्वं वर्तते अतः दण्डः दण्डध्वंसस्य कारणं। यतः दण्डे प्रतियोगित्वं वर्तते अतः दण्डजन्यः दण्डध्वंसः। प्रतियोगित्वेन रूपेण दण्डजन्यः दण्डध्वंसः। प्रतियोगित्वावच्छिन्नकारणता निरूपितकार्यताश्रयः दण्डध्वंसः। सम्यक्। समानः न्यायः अत्रापि अतिदेष्टुं शक्यते। परामर्शजन्यः परामर्शध्वंसः, परामर्शनिष्ठकारणता निरूपितकार्यताश्रयः परामर्शध्वंसः। परामर्शनिष्ठकारणतायाः अवच्छेदकं किम्? प्रतियोगित्वं। यतः परामर्शे प्रतियोगित्वं वर्तते अतः परामर्शः परामर्शध्वंसस्य कारणम्। प्रतियोगित्वेन रूपेण परामर्शस्य कारणत्वं। प्रतियोगित्वेन परामर्शजन्यः परामर्शध्वंसः। सम्यक्। इतः परं संस्कारं प्रति किं कारणमिति चिन्तयन्तु। परामर्शजन्यः परामर्शसंस्कारः खलु। तर्हि संस्कारं प्रति किं कारणं? यथा रूपं प्रति स्वाश्रयः द्रव्यं कारणं, ध्वंसं प्रति प्रतियोगी कारणं, तद्वत् संस्कारं प्रति किं कारणम्? अनुभवः। सम्यक् खलु? इति केषाञ्चित् मतं। नैयायिकैरपि नवीनैः स्मृतेरपि संस्कारजनकत्वं स्वीकृतं। ज्ञानसामान्यस्य संस्कारजनकत्वं तैः स्वीकृतमस्ति, किन्तु तर्कसङ्ग्रहं वा न्यायबोधिनीं वा पश्यामः चेत् अनुभवजन्यः संस्कारः इति खलु। अनुभवजन्यः स्मृतिहेतुः, अनुभवजन्या स्मृतिहेतुः भावना इति खलु। तर्हि अनुभवः संस्कारस्य कारणम्। सम्यक्। तर्हि यतः परामर्शः अनुभवः अतः परामर्शः स्वसंस्कारस्य कारणम्। सम्यक् खलु। यतः परामर्शे अनुभवत्वम् अस्ति अतः परामर्शः संस्कारं स्वसमानविषयकं संस्कारं जनयति। स्पष्टम्? अवगन्तुं शक्यते? तर्हि अनुभवत्वेन रूपेण परामर्शजन्यः परामर्शसंस्कारः, अनुभवत्वेन परामर्शजन्यः परामर्शसंस्कारः। अनुभवत्वं परामर्शनिष्ठकारणतायाः अवच्छेदकम्। सम्यक्। अनुभवत्वावच्छिन्नकारणता निरूपितकार्यताश्रयः परामर्शसंस्कारः। सम्यक्। अस्माभिः कदापि अवच्छेदकधर्मः कः इति प्रश्नस्य उत्तरं वक्तव्यं चेत्
इदमेव चिन्तनीयमस्ति। किमर्थं तादृशः कः धर्मः अस्ति, यः धर्मः अस्ति इति कृत्वा इदं तस्य कारणं भवति। इदं सम्यक् आलोच्यते चेत् कुत्रापि कारणतावच्छेदकं किम् इत्युक्ते क्लेशो न भवति। केन रूपेण कारणत्वम् इति सम्यक् ज्ञातव्यम्। अनुभवत्वेन रूपेण परामर्शस्य परामर्शसंस्कारं प्रति कारणत्वम्, प्रतियोगित्वेन रूपेण परामर्शस्य परामर्शध्वंसं प्रति कारणत्वम्। सम्यक् सम्यक् खलु? अग्रे किमस्ति अन्यत् स्थलं? परामर्शः अनुव्यवसायस्य कारणं। कुतः? अनुव्यवसायं प्रति व्यवसायः कारणम्। सम्यक् वा? अनुव्यवसायं प्रति व्यवसायः कारणम्। कुतः इति ज्ञायते वा? अनुव्यवसायः खलु, व्यवसायस्य पश्चादेव भवति। प्रथमस्य ज्ञानस्य कृते अनुव्यवसायः इति नाम कर्तुं न शक्यते। आदौ व्यवसायात्मकं ज्ञानं, पश्चात् अनुव्यवसायात्मकं ज्ञानम्। अनुव्यवसाये व्यवसायोऽपि विषयः। यथा पश्यतु, घटम् अहं जानामि इति खलु अनुव्यवसायस्य आकारः उच्यते। घटेन्द्रियसन्निकर्षे जाते सति प्रथमतः अयं घटः इत्येव ज्ञानं जायते। इदं व्यवसायात्मकं ज्ञानमिति उच्यते। पश्चात् घटमहं जानामि इति वा घटविषयकज्ञानवानहम् इति वा ज्ञानं जायते। सम्यक् खलु? तर्हि द्वितीयं ज्ञानम् अनुव्यवसायः इति उच्यते। सम्यक् अस्ति? अनुव्यवसायं प्रति किं कारणं? व्यवसायात्मकं ज्ञानं कारणं। सम्यक्? तर्हि केषुचित् एवं वर्णनमस्ति, विषयत्वं व्यवसायस्य अस्ति इति कृत्वा विषयत्वेन रूपेण व्यवसायः अनुव्यवसायस्य कारणम् इति वा, व्यवसायत्वेन रूपेण व्यवसायः अनुव्यवसायस्य कारणम् इति वा, मतद्वयमपि तिष्ठतु। अस्माकं किम् अपेक्षितं? परामर्शात् परामर्श अनुव्यवसायो भवति खलु। कुतः? परामर्शे व्यवसायत्वं वर्तते अथवा परामर्शे विषयत्वं वर्तते। किमपि एकं स्वीकुर्वन्तु। सम्यक् वा? अवगतं न वा? मतद्वयं वर्तते। व्यवसायस्य अनुव्यवसायं प्रति कारणत्वं कुतः? व्यवसाये व्यवसायत्वं वर्तते इति कृत्वा अनुव्यवसायं प्रति कारणत्वम् इति एकम्। अथवा व्यवसाये विषयत्वं वर्तते। यथा दण्डः दण्डज्ञानस्य कारणं कुतः? विषयत्वं वर्तते इति। तद्वत् व्यवसायः अनुव्यवसायस्य कारणं कुतः? विषयत्वं वर्तते इति कृत्वा। सम्यक् अवगतं वा? तर्हि परामर्शः विषयः इति कृत्वा अनुव्यवसायस्य कारणं। परामर्शे विषयत्वम् अस्ति, अतः परामर्शजन्यः परामर्श अनुव्यवसायः। सम्यक्? विषयत्वेन रूपेण परामर्शः परामर्श अनुव्यवसायस्य कारणं। विषयत्वेन परामर्शजन्यः परामर्श अनुव्यवसायः। सम्यक् अस्ति? प्रतियोगित्वेन परामर्शजन्यः परामर्शध्वंसः। अनुभवत्वेन परामर्शजन्यः परामर्शसंस्कारः। विषयत्वेन परामर्शजन्यः परामर्श अनुव्यवसायः। सम्यक्? एकमेव स्थलम् अवशिष्टम्। परामर्शजन्या अनुमितिः। परामर्शत्वेन परामर्शजन्या अनुमितिः। अवगतं वा? परामर्शः अनुमितेः कारणं कुतः? परामर्शत्वात्। दण्डः दण्डरूपस्य कारणं कुतः? दण्डत्वादिति न, द्रव्यत्वात्। सम्यक् अवगतं खलु? परामर्शः परामर्शध्वंसस्य कारणं कुतः? प्रतियोगित्वात्। तद्वत् परामर्शः अनुमितेः कारणं कुतः? परामर्शत्वात्। यतः तस्मिन् परामर्शत्वं वर्तते अत एव अनुमितेः कारणं। यतः दण्डे दण्डत्वं वर्तते अतः दण्डः घटस्य कारणं। सम्यक्? तद्वत् यतः परामर्शे परामर्शत्वं वर्तते, परामर्शत्वेन रूपेण परामर्शः अनुमितेर्जनकः। सम्यक्? तर्हि परामर्शत्वेन परामर्शजन्या अनुमितिः। प्रतियोगित्वेन परामर्शजन्यः ध्वंसः। विषयत्वेन परामर्शजन्यः अनुव्यवसायः। अनुभवत्वेन परामर्शजन्यः परामर्शसंस्कारः। सम्यक्? परामर्शनिष्ठकारणता निरूपितकार्यताश्रयः अनुमितिः।
तत्र परामर्शनिष्ठकारणतायाः अवच्छेदकं किं परामर्शत्वम् परामर्शत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयः अनुमितिः सम्यक् प्रतियोगित्वावच्छिन्नकारणतानिरूपितकार्यताश्रयः परामर्शध्वंसः सम्यक् अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयः परामर्शसंस्कारः विषयत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयः परामर्शीय अनुव्यवसायः स्पष्टं तर्हि अनुमितेर्लक्षणं मया एवं क्रियते परामर्शत्वेन परामर्शजन्यत्वम् अनुमितेर्लक्षणं परामर्शत्वेन परामर्शजन्या अनुमितिः एकमेव दलं पर्याप्तम् इतः परं ज्ञानत्वं नापेक्षितं पश्यतु इतोपि लाघवं सम्पादितम् अन्यथा अनुव्यवसाय अतिव्याप्तिवारणार्थम् इतोपि एकं दलं योजनीयम् इत्युक्ते त्रीणि दलानि भविष्यन्ति महद्गौरवम् इदानीम् अहम् अनेन उपायेन किं कृतवान् परामर्शत्वेन परामर्शजन्या अनुमितिः इति उक्तं खलु कुत्रापि अतिव्याप्तिर्नास्ति केवलं परामर्शजन्या अनुमितिः परामर्शजन्यत्वम् अनुमितेर्लक्षणमिति एतावदेव यदि अहं वदामि चेत् किं भवति परामर्शध्वंसे अतिव्याप्तिर्भवति परामर्शसंस्कारे अतिव्याप्तिर्भवति परामर्श अनुव्यवसाये अतिव्याप्तिर्भवति तद्वारणार्थं मया केवलं किं कृतं कारणतावच्छेदकधर्मस्य निर्देशः कृतः केन रूपेण परामर्शजन्यानुमितिः परामर्शत्वेन रूपेण परामर्शजन्या अनुमितिः परामर्शत्वेन परामर्शजन्यत्वम् अनुमितेर्लक्षणम् इतः परं कुत्रापि अतिव्याप्तिर्नास्ति परामर्शजन्याः अनेके पदार्थाः स्युः किन्तु परामर्शत्वेन परामर्शजन्या एका एव अनुमितिः इत्युक्ते एकः एव पदार्थः अनुमितिरूपः सम्यक् अस्ति तर्हि किञ्चित् कालं स्थगनं कृत्वा 10 मिनिट्स् मध्ये पुनः तर्हि एतावत्पर्यन्तम् अस्माभिः किं दृष्टम् इत्युक्ते इदानीं संक्षेपेण एतावदेव स्मरन्ति चेदपि बहु उपकाराय भविष्यति अनुमितेर्लक्षणं यदा चिन्तितं तदानीं परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणं दलकृत्यम् अपि उक्तं तथापि परामर्शजन्यत्वे सति ज्ञानत्वम् इति लक्षणं यदि स्यात् तथापि परामर्श अनुव्यवसाय अतिव्याप्तिर्भवत्येव तद्वारणार्थं किं कर्तव्यम् इति चिन्तनम् आरब्धम् तत्र परामर्शनिष्ठकारणतावच्छेदकधर्मस्य योजनं निवेशः क्रियते चेत् लघुना उपायेन अतिव्याप्तिः परिहर्तुं शक्यते इति चिन्तितम् तथा च परामर्शत्वेन परामर्शजन्यत्वम् अनुमितेर्लक्षणम् इति आगतम् वेदान्तपरिभाषाग्रन्थे अपि अनुमितेर्लक्षणम् एतादृशमेव वर्तते व्याप्तिज्ञानत्वेन व्याप्तिज्ञानजन्या अनुमितिः इति वर्तते अथ अनुमानं निरूप्यते अनुमितिकरणम् अनुमानम् अनुमितिश्च व्याप्तिज्ञानत्वेन व्याप्तिज्ञानजन्या इति अस्ति तत्रापि व्याप्तिज्ञानत्वेन व्याप्तिज्ञानजन्या अनुमितिः इति कुतः उक्तम् इत्युक्ते अनुव्यवसाये अतिव्याप्तिवारणाय एव इति अग्रिमपङ्क्तौ अस्ति ततः एव अयं विचारः मया स्वीकृतः तर्कसङ्ग्रहे योजितः यद्यपि अनुमितिलक्षणं किम् इति बोधने मम तात्पर्यं नास्ति अवच्छेदकधर्मः कया विधया चिन्तनीयः इति बोधने एव मम तात्पर्यम् तर्हि तानि वाक्यानि भवन्तः स्मरन्ति चेत् अवश्यम् अवच्छेदकधर्मः कथम् अन्वेष्टव्यः किम् अवच्छेदकम् इत्युक्ते कथं चिन्तनं कर्तव्यं यथा ह्यः
मया अत्यन्तं सरलम् एकम् उक्तमासीत् समवायिकारणं किम् इत्युक्ते किं चिन्तनीयं समवायसम्बन्धेन कार्यं कुत्र वर्तते इति चिन्तनीयं तद्वत् अवच्छेदकं किम् इति प्रश्ने सति किं चिन्तनीयं तादृशः धर्मः अन्वेष्टव्यः यः धर्मः अस्ति चेदेव तत्र कारणता वा आधेयता वा अवच्छेदकता वा इदानीम् अवच्छेदकधर्मः केवलं कारणतायाः एव अवच्छेदं करोति इति नास्ति अवगतं खलु प्रतियोगितावच्छेदको धर्मः कः इत्युक्ते केन रूपेण प्रतियोगित्वं वर्तते इति कारणतावच्छेदको धर्मः इत्युक्ते केन रूपेण कारणत्वं सरलः अर्थः अयमेव कारणतावच्छेदकं किम् इत्यस्य केन रूपेण कारणत्वं कः धर्मः अस्ति इति कृत्वा इदम् अस्य कारणं भवति प्रतियोगितावच्छेदकं नाम किं तर्हि केन रूपेण अयं प्रतियोगी भवति प्रतियोगितावच्छेदकः इति श्रुतं स्यात् खलु प्रतियोगितावच्छेदको धर्मः इति श्रुतं खलु तत्र किं चिन्तनीयं केन रूपेण प्रतियोगित्वम् इति प्राधान्येन अंशद्वयं पुनः पुनः आगच्छति कारणतावच्छेदकं प्रतियोगितावच्छेदकं सम्यक् इदम् अवगतं वा अत्र कोऽपि प्रश्नः अस्ति वा अस्मिन् विषये प्रश्नः नास्ति सर्वं सरलं वर्तते सुगमम् इदानीम् अवगतः खलु विचारः तर्हि कुत्रापि अवच्छेदकधर्मस्य विषये चिन्तनं कर्तव्यं चेत् इयं शैली उपयुज्यताम् अनया शैल्या चिन्तनं क्रियताम् इयं रीतिः अनुसरणीया सम्यक् जातम् इतः परं 10 निमेषाः सन्ति 10 निमेषेषु केषाञ्चित् पदानां सम्यक् अर्थं वदामि प्रतियोगित्वम् अनुयोगित्वम् इति पदं श्रुतं वा प्रतियोगित्वम् अनुयोगित्वम् इति पदं श्रुतं वा तेषां पदानाम् अर्थो ज्ञायते वा यस्य अभावः उच्यते सः प्रतियोगी यस्मिन् अभावः उच्यते सः अनुयोगी इति श्रुतं खलु इतोपि एकम् अंशं तत्र योजयन्तु इतोपि एकः अंशः योजनीयः सम्बन्धो वा अभावो वा यस्य उच्यते सः प्रतियोगी इति यस्य अभावः उच्यते सः अभावप्रतियोगी यस्य सम्बन्धः उच्यते सः सम्बन्धस्य प्रतियोगी अवगतं वा न्यायशास्त्रे अभावप्रतियोगित्वमेव न विवक्षितं बहुत्र सम्बन्धप्रतियोगित्वम् अपि विवक्षितं वर्तते तर्हि तादृशस्थले सम्बन्धस्य प्रतियोगी कः इति प्रश्नः न भवेत् अतः अहं वदामि सम्बन्धो वा अभावो वा यस्य उच्यते सः प्रतियोगी अभावस्य उच्यते चेत् सः अभावप्रतियोगी सम्बन्धस्य प्रतियोगी इत्यपि एका कल्पना वर्तते अहम् अधुनैव तर्कसङ्ग्रहस्थमेव उदाहरणं वदामि येन च सम्बन्धस्यापि प्रतियोगी भवति इति अवगन्तुं शक्यते सम्यक् वा तर्हि सम्बन्धो वा अभावो वा यस्य उच्यते सः सम्बन्धस्य अभावस्य वा प्रतियोगी सम्यक् सम्बन्धस्य अभावस्य सम्बन्धो वा अभावो वा यत्र उच्यते सः सम्बन्धस्य अभावस्य वा अनुयोगी सम्यक् वा इदं कुत्र उपयुज्यते इत्युक्ते एतैरधुना उक्तं खलु सन्निकर्षविषये अपि किञ्चित् उच्यतां तर्हि सन्निकर्षस्य विषये सन्निकर्षाणां निरूपणं न करोमि किन्तु तत्र कानिचित् पदानि आगतानि तेषां पदानां सम्यक् अर्थः ज्ञातव्यः अस्ति संयुक्तः इति पदमागतं वा संयोगी इत्यपि पदमागतं पदद्वयं श्रुतं वा
संयुक्तः संयोगी। न श्रुतं वा? अनयोः कोऽपि भेदो वर्तते वा इति उच्यताम्। संयुक्तः संयोगी। एतादृशमेव अन्यत् पदद्वयं वदामि। समवेतः समवायि भेदः अस्ति वा? समवेतः समवायि, पुल्लिङ्गे चेत् समवायी, नपुंसकलिङ्गे चेत् समवायि। भेदः अस्ति न वा? अस्ति भोः, भेदः अस्ति। तदेव यस्य समवायः सः समवेतः, यस्मिन् समवायः सः समवायि। इत्युक्ते किम्? समवायस्य प्रतियोगी समवेतः, समवायस्य अनुयोगी समवायि। यद्यपि समवायः कश्चित् सम्बन्धः, सम्बन्धत्वादेव द्विनिष्ठः। सम्बन्धः इत्युक्ते द्वयोरेव भवेत्। द्वयोः खलु सम्बन्धः, द्वयोः खलु सम्बन्धः। तर्हि समवायः तत्राप्यस्ति अत्राप्यस्ति, किन्तु सम्यक् परिष्कृतया शैल्या वक्तव्यं चेत् एकः समवेतः वर्तते, अपरः समवायी वर्तते। पश्यन्तु, गुणगुणिनोः समवायसम्बन्धः, किन्तु सर्वदापि गुणः गुणिनि समवेतः। गुणी समवायी, गुणः समवेतः। सम्यक्? समवायि कारणम् इति उच्यते खलु, तत्र कर्मधारय समासः। समवायि च तत् कारणं च समवायि कारणम्। अवगम्यते वा? समवायि इत्युक्ते यस्मिन् समवायः वर्तते। गुणस्य समवायः द्रव्ये वर्तते, अतः द्रव्यं समवायि कारणम्। अवयवी अवयवेषु समवायसम्बन्धेन वर्तते, अतः अवयवी समवेतः, अवयवाः समवायि कारणं भवन्ति। सम्यक् वा? इदम् अवगतं वा? अवगतं वा? यस्य समवायः सः समवेतः इत्युक्ते समवाय प्रतियोगी। समवेतत्वं नाम समवाय प्रतियोगित्वं, समवायित्वं नाम समवाय अनुयोगित्वम्। इदं मया किमर्थम् उच्यते इत्युक्ते, अग्रे सम्बन्धप्रतियोगित्वं बहुत्र ग्रन्थे आगच्छति। तत्काले अस्माभिः इदं चिन्तितमेव न भवति, सम्बन्धस्यापि प्रतियोगी वर्तते, अनुयोगी वर्तते। यतोहि बालपाठे सर्वदा इदमेव पाठयन्ति। किं? यस्य अभावः उच्यते सः प्रतियोगी, यस्मिन् अभावः उच्यते सः अनुयोगी। सत्यमेव, अत्र कोऽपि दोषो नास्ति। किन्तु इतोपि ज्ञातव्यं, यस्य सम्बन्धः उच्यते सोऽपि प्रतियोगी, सः सम्बन्धस्य प्रतियोगी। अभावस्य प्रतियोगी इति न उक्तं। यस्य सम्बन्धः उच्यते सः प्रतियोगी, यस्मिन् सम्बन्धः उच्यते सः सम्बन्धस्य अनुयोगी। अतएव समवेतः इति पदस्य अन्यः अर्थः समवायि इति पदस्य अन्यः अर्थः। सम्यक् वा? तर्हि इतः परं जागरूकतया व्यवहारः क्रियताम्। कुत्र समवायित्वं वर्तते, कुत्र समवेतत्वं वर्तते इति सम्यक् ज्ञात्वा व्यवहारः कर्तव्यः। यतोहि द्वयोः पदयोः अर्थः भिद्यते। सम्यक्? रूपं द्रव्ये समवेतं, द्रव्यं तु रूपस्य समवायि। सम्यक्? क्रिया क्रियावति समवेता, क्रियावत् द्रव्यं तु समवायि। सम्यक्? अवयवी अवयवेषु समवेतः, अवयवाः समवायिनः।
सम्यक् अस्ति? अत्र डौट् अस्ति वा कस्यापि? पटः तन्तुषु वर्तते, पटे तन्तवः न वर्तन्ते। पटः तन्तुषु वर्तते, घटः कपालद्वये समवायसम्बन्धेन वर्तते। सम्यक्, कपालस्तु समवायस्य प्रतियोगी, सॉरी, घटः समवायस्य प्रतियोगी, कपालद्वयं समवायस्य अनुयोगी। पटः समवायस्य प्रतियोगी, तन्तवः समवायस्य अनुयोगिनः। पटे तन्तवः वा तन्तुषु पटः वा इत्यत्र डौट् अस्ति वा कस्यापि? बहूनाम् अहं यत्र पाठयामि तत्र डौट् अस्ति एव सर्वेषां। नैयायिकाः किमपि वदन्ति इति वदन्ति। पटे तन्तवः सन्ति खलु, तन्तुषु पटः वर्तते वा? पटे तन्तवः सन्ति इति लोके प्रयोगः अस्ति न वा? तर्हि सः दुष्टः प्रयोगो वा? लोकाः मूर्खाः, सर्वे पामराः, किञ्चिदपि शास्त्रं न जानन्ति। यतो हि शास्त्रे एव एतादृशः प्रयोगः दृष्टः, तन्तुषु पटः इति। लोके सर्वत्र तर्कसङ्ग्रह पठनात् प्राक् भवन्तः वदन्ति स्म वा तन्तुषु पटो वर्तते इति? पटे तन्तवः सन्ति इत्येव खलु सर्वैरुच्यते। तर्हि किं सत्यं? किं भाति? पटे तन्तवः वर्तन्ते इति सम्यग् वा, तन्तुषु पटः वर्तते इति सम्यग् वा? कुतः इति युक्तिः उच्यताम्। तर्कशास्त्रं खलु, का युक्तिः? श्रुतिस्तु नास्ति। श्रुतिरस्ति चेत् क्लेशः एव नास्ति। आस्तिकैः सर्वैः श्रद्धया सः अर्थः अभ्युपगन्तुं शक्यते। स्वर्गकामो यजेत, यागः स्वर्गस्य साधनं। का युक्तिः इत्युक्ते तत्र कापि युक्तिर्नास्ति। युक्त्या साधयितुं शक्यते वा? अस्मिन् जन्मनि विहितः यागः अनुष्ठीयते चेत् कदाचिदनन्तरं स्वर्गो भविष्यति इति युक्त्या साधयितुं शक्यते वा? नैव शक्यते। तत्र श्रुतिरेव प्रमाणं। किन्तु पटे तन्तवः सन्ति वा, तन्तुषु पटः वर्तते वा इत्यत्र श्रुतिः किमर्थं? युक्त्या चिन्तयितुं शक्यते खलु। का युक्तिः तत्र? तन्तवः अपसार्यन्ते चेत् पटः न भवति। तर्हि किं भवति? तन्तवः एव भवन्ति। तेन तन्तवः अपसारयन्ति चेत् तन्तवः एव भवन्ति, तेन किम्? सम्यक्। अन्तिमतः गत्वा तन्तवः एव भवन्ति, किन्तु पटः इति कारणं अन्तिमतः गत्वा पटः एव स्थास्यति, परन्तु पटः अन्तिमतः न भवति, तन्तवः एव भवति। सम्यक्, भवद्भिः यदुच्यते तत् सम्यक् एव, किन्तु सा अत्र युक्तिर्वा? युक्तिः समीचीना, किन्तु अन्यत् किञ्चित् सा। अहं किं पृच्छामि, तादृशीम् एकां युक्तिं वदन्तु यया युक्त्या इदं स्फुटम् अवगन्तुं शक्यते यत् पटे तन्तवः न, किन्तु तन्तुषु पटः। अहम् अत्यन्तं समीचीनाम् एकां युक्तिं वदामि, सा युक्तिः स्मर्यते चेत् पुनः कदापि एतादृशः प्रश्नः एव न भवति। कार्यकारणभावस्थलं यत्र यत्र वर्तते तत्र सर्वत्रापि इयं युक्तिः अनुसन्धेया। का युक्तिः इत्युक्ते, पटे तन्तवः भवन्ति इति यदि स्वीक्रियेत तर्हि पटस्य उत्पत्तेः प्राक् तन्तवः कुत्र आसन् इति वक्तव्यम्। यैरुच्यते पटे तन्तवः ते प्रष्टव्याः, तर्हि पटस्य उत्पत्तेः प्राक् तन्तवः कुत्र आसन्? युक्तिरवगता वा? पटः अनन्तरं खलु उत्पद्यते, तन्तवः पूर्वमेव वर्तन्ते। तर्हि पटे तन्तवः वर्तन्ते इत्युक्ते पटस्य उत्पत्तेः प्राक् तर्हि कुत्र आसन्? नासन् वा? आसन्नेव। किम् आदौ उत्पद्यते? तन्तवः खलु आदौ उत्पद्यन्ते, पटस्तु पश्चात् उत्पद्यते। तर्हि पटे तन्तवः सन्ति इत्युक्ते प्रष्टव्यं, पटस्य उत्पत्तेः प्राक् तर्हि कुत्र आसन् तन्तवः? समीचीना अस्ति खलु युक्तिः? सम्यक्। पूर्वं तत्र अवयवाः भवन्ति, अनन्तरं खलु अवयवी भविष्यति।
अवयवी पूर्वमस्ति तत्र अवयवाः शरीरे हस्तपादादयः न सन्ति भोः हस्तपादादिषु शरीरं वर्तते अवगम्यते वा अवयवाः पूर्वं भवेयुः वा अवयवी पूर्वं भवेद् वा अवयवी इत्यस्य पदस्यैव अर्थः अवयवाः सन्ति इति अवयवाः सन्ति चेत् खलु सः अवयवी इति व्यपदेष्टुं शक्यते तन्तवः पूर्वमपेक्षिताः पश्चात्पटो भविष्यति सम्यक् इयम् एका युक्तिः स्मर्तव्या का युक्तिः पटे तन्तवः सन्ति इति ये वदन्ति ते प्रष्टव्याः पटस्य उत्पत्तेः प्राक् तन्तवः कुत्र आसन् सः उत्तरं न वदिष्यति सम्यक् किन्तु तथापि एकमत्र आलोचनीयं जनास्तु पटे तन्तवः सन्ति इति वदन्ति एव सः अबद्धः व्यवहारः इति न तस्य व्यवहारस्य शास्त्रीयया शैल्या उपपादनम् अस्माकं दायित्वम् अस्माभिः कर्तव्यं पटे तन्तवः सन्ति इति लोकाः वदन्त्येव तेषां कृते शास्त्रं पाठयित्वा तन्तुरादौ आसीद् वा पटः पश्चादस्ति इति सर्वं न वक्तव्यं तस्य व्यवहारस्य उपपादनार्थं यत्नः कर्तव्यः पटे तन्तवः इति प्रयोगः अस्ति खलु पटे तन्तवः तत्र सप्तम्याः समवायित्वम् अर्थः पटसमवायिनस्तन्तवः इति तर्हि क्लेशः एव नास्ति पटाधिकरणकः तन्तव पटरूपे अधिकरणे वर्तन्ते इति मास्तु अधिकरणसप्तमी मास्तु न्यायशास्त्रे विभक्तीनां बह्वर्थता वर्तते यथा विषयसप्तमी वर्तते अधिकरणसप्तमी वर्तते एकवारं मुक्तावली पुस्तकं किम् उपजीव्यते भवद्भिः तद् किं पुस्तकम् उपयुज्यते मुक्तावल्याः कृष्णवल्लभाचार्याणां टीका अस्ति खलु तत्र परिशिष्टम् एकवारं पश्यन्तु विभक्तीनाम् अर्थाः निरूपिताः सप्तम्याः कति अर्थाः उक्ताः तत्र एकः अर्थः समवायित्वमिति तर्हि पटे तन्तवः इत्यस्य पटसमवायिनः तन्तवः इत्यर्थः तर्हि क्लेशो नास्ति खलु पटस्य समवायकारणं तन्तुः इति आशयः सः प्रयोगः अपि उपपादितो भवति पटाधिकरणकाः तन्तवः इति किमर्थम् सम्यक् अनया एव रीत्या चिन्तनं कर्तव्यं समवेतत्वं नाम ज्ञातं समवायित्वं नाम ज्ञातं समवायित्वं नाम समवाय अनुयोगित्वं समवेतत्वं नाम समवाय प्रतियोगित्वम् एवमेव संयुक्तत्वं नाम किं संयोगित्वं नाम किम् इति दृष्ट्वा स्थापयन्तु तेन सन्निकर्षनिरूपणावसरे अत्यन्तं सौलभ्यम् संयुक्तसमवायः इति अस्ति खलु संयुक्तं किं समवेतं किम् इति पदानाम् अर्थः ज्ञायते चेत् सम्यक् ज्ञातुं शक्यते अन्यथा सामान्यतः वयं चिन्तयामः द्वयोः पदयोः अर्थः न भिन्नः इति चिन्त्यते संयोगित्वं संयुक्तत्वं समानमेव खलु इति प्रत्ययः केवलं भिद्यते अर्थस्तु समानः इति चिन्तनं मास्तु न्यायशास्त्ररीत्या किञ्चित् वैलक्षण्यम् अस्त्येव सम्यक् अवगतं तर्हि चतुर्णाम् अपि अर्थः सम्यक् ज्ञातव्यः तत्किञ्चित् 10 निमेषाः एव अवशिष्टाः सन् इति कृत्वा अहम् इदमेव उक्तवान् श्वः पक्षतां वा हेत्वाभासं वा पश्यामः अस्तु वा कोऽपि प्रश्नः अस्ति मम शैल्यां वैलक्षण्यं सम्पादनीयमस्ति वा अथवा अहं यथा वदामि तथा चिन्ता नास्ति क्लेशो नास्ति खलु समापयामः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।